श्रीशैलेशदयापात्रं देवक्त्यादिगणार्णं यतीन्द्रपूर्णमुन्देरं जयामातरं मुनिं लक्ष्मीनाथसमारम्भां नादयामनमध्यममस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ఓం నమో వెంకటేశాయ. తూంకుంట స్వయంభూ సింహం శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి క్షేత్రంలో జరుగుతున్నటువంటి నిత్య వేద పారాయణంలో భాగంగా ఈరోజు ఋగ్వేదంలోని అథ ఏకోన వింశో వర్గ పారాయణాన్ని మనం ఈరోజు పఠనం చేసుకుంటున్నాం. జయశ్రీమన్నారాయణ. ఉపోరదేషు వృషతీరయుక్మః ప్రష్టిర్వహతి రోహితః ఆవోయామాయ పృథివీ చిదశ్రోదభీవయంతమానుషాః आवो मुक्षोतनायकं रुद्रावो वृणेमहे गन्तानोनं नो वसा यदा पुरेत्था कन्वाय बिभ्युषे युष्मेषितो मरुतो मत्येषित आयो न आभ्यईशते वितं युयोदय वसो व्योजसा वियुष्माकाभिरोति बहारोतिभिः असामिः प्रयज्यवः कन्नं तदप्रचेतसः असामिभिर्मरुता आन ओतिभिर्गन्धा वृष्टिन्न विद्युतः आसाम्योजो बिभृता सुधानवो ओसामि धोतयः शवः ऋषिद्विषे मरुतः परिमन्यवः इषुं न सृजत द्विषम्. ओम शांति शांति शांति. ओम उत्तिष्ठ ब्राह्मणस्पते देवयन्तस्वे महे उपप्रयस्तु मरुतः सुदानव इन्द्राप्राशुर्भवासवाः त्वामिद्धि सहसस्पुत्रमत्यापभ्रोते धने हिते सुवीर्यं मरुताश्वस्यं दधीतयो वाजगेः प्रेतु ब्राह्मणस्पतिः प्रदेव्येतु सूनृता आच्छावीरं नर्यं प्रग्नीरादसं देवायज्ञं न इन्दुनः यो वाघते ददादिशो नरं वसुदत्ते अक्षितिः स्रवः तस्मा इलां सुवीरामा यजामहे सुप्रतोर्तिमनेहसं प्रसूनं ब्राह्मणस्पतिर्मन्त्रं वदद्युक्षं यस्मिन्निन्द्रो वर्णो मित्रो अर्यमा देवा ॐ काशिचक्रिरे. ॐ तमेदवोचे मा विदधेषु शम्भुवं मन्त्रं देवानेहसम् इमां च वाचं प्रतिहर्यदा नरो विश्वेद्वामावो अश्नवत् को देवयन्तमश्नवज्जनं को वृक्त बर्हिषं प्रप्रदाश्वान् पश्याभिरस्थितान्तर्वासक्षयं दधे उपक्षतं पृञ्चीत हन्ति राजभिर्भये चित्सुक्षितं ददे नास्य वर्तानतरुता महाधनेनार्भे अस्ति प्रजिनः. ॐ शान्ति शान्ति शान्तिः. ॐ सहना भवतो सहना भुनक्तो सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै. ओम शांति शांति शांति. ओम सहना भवतो सहना भुनक्तो सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै. ओम शांति शांति शांति.